శ్రీ విష్ణు రూపాయ నమ శివాయ. అందరికీ నమస్కారం. అరుణగిరి స్పిరిచువల్ లైఫ్కి స్వాగతం. మీరు మొదటిసారిగా మా ఛానల్ చూస్తున్నట్లయితే ఇలాంటి మరెన్నో మంచి మంచి వీడియోస్ కోసం తప్పకుండా సబ్స్క్రైబ్ చేసి ఈ ఛానల్ని ముందుకు తీసుకెళ్తారని ప్రార్థిస్తున్నాము. దేవాఊచుః క్షమస్వ భగవత్యంబ క్షమాశీలే పరాత్పరే శుద్ధసత్వస్వరూపే చ కోపాదిపరివర్జితే ఉపమే సర్వసాధ్వీనాం దేవీనాం దేవపూజితే త్వయా వినా జగత్సర్వం ఋతతుల్యం చ నిష్ఫలం సర్వసంపత్స్వరూపా త్వం సర్వేషాం సర్వరూపిణీ రాసేశ్వర్యధిదేవీ త్వం త్వత్కళాః సర్వయోషితః कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च बृन्दावनवने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मीः राजगृहे गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवताः सर्वाः मुनयो मनवस्तथा रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्ठतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम्। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेद्ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यामतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं। भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियम्। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेद्ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वद्धर्ममोक्षसुहृत्प्रदम् इति सर्वदेवकृत श्रीलक्ष्मीस्तोत्रम्।